मन्त्रपुष्पम् ॐ धाता परस्ताद्यमुदा जहार शक्रप्र विद्वान् प्रतस्य तस्रः तमेवम् विद्वानमृतयः भवते नान्यः पन्था अयनाय विद्यते सहस्रशेरुषम् देवम् विश्वाक्षम् विश्वशम्भुवम् विश्वन्नारायणम् देवमक्षरम् परमम् पदम् विश्वतः परमान्नित्यम् विश्वन्नारायणगुम् हरिम् विश्वमेवेदम् पुरुषस्तद्विश्वमुपजीवते पतिम् विश्वस्यात्मेश्वरगुम् शाश्वतगुम् शिवमच्युतम् नारायणम् महाज्ञेयम् विश्वात्मानम् परायणम् नारायणपरा ज्योतिरात्मा नारायणः परः नारायणपरम् ब्रह्मतत्त्वम् नारायणः परः नारायणपराध्याताध्यानम् नारायणः परः यश्च किञ्चिज्जगत् सर्वम् दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वम् व्याप्य नारायणस्थितः अनन्तमर्जयम् कविगुम् समुद्रेऽन्तम् विश्वशम्भुवम् पद्मकोशप्रदेकाशगुम् हृदयम् चाप्यथोमुखम् अथो निश्चापि तस्यान्तेनाभ्यामुपतिष्ठते ज्वालमालाकुलम् भाते विश्वस्यायतनम् महत सन्ततगुम् शिलाभिस्तुलम् वत्याकोशसन्निभम् तस्यान्ते शशरगम् सूक्ष्मम् तस्मिन् सर्वम् प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वाच्यर्विश्वतामुखः स्वाग्रभुज्विभजन् तिष्ठन्नाहारमजरः कविः त्रियगोधमदस्यायैरस्मयस्तस्य सन्तत सन्तापयति स्वम् देहमापादलमस्तकः तस्य मध्ये वह्निशिका अणीयोर्दा व्यवस्थितः नीलोयतमज्जस्तादुज्ज्वल्लेकेव भास्वरा नीवारशोकवत्तन्वीपीता वा स्वच्छणोपमा तस्या शिखाया मज्जे परमा आत्मा व्यवस्थितः स ब्रह्म शिव सहरिसेन्द्रस्वाक्षरपरमस्वरा योपाम् पुष्पम् वेद पुष्पवान् प्रजावान्पसमान् भवते चन्द्रमा वा अपाम् पुष्पम् पुष्पवान् प्रजावान्पसमान् भवते एवम् वेद योपामायतनम् वेद आयतनवान् भवते अग्निर्वा अपामायतनम् आयतनवान् भवते यो अग्नेरायतनम् वेद आयतनवान् भवते आपो वा अग्नेरायतनम् आयतनवान् भवते य एवम् वेद योपामायतनम् वेद आयतनवान् भवते वायुर्वा अपामायतनम् आयतनवान् भवते यो वायोरायतनम् वेद आयतनवान् भवते आपो वै वायोरायतनम् आयतनवान् भवते एवम् वेद योपामायतनम् वेद आयतनवान् भवते असं वै तपन्नपामायतनम् आयतनवान् भवते यो मुष्यतवत आयतनम् वेद आयतनवान् भवते आपो वा अमुष्यतवत आयतनम् आयतनवान् भवते एवम् वेद योपामायतनम् वेद आयतनवान् भवते चन्द्रमा वा अपामायतनम् आयतनवान् भवते यश्चन्द्रमस आयतनम् वेद आयतनवान् भवते आपो वै चन्द्रमस आयतनम् आयतनवान् भवते एवम् वेद योपामायतनम् वेद आयतनवान् भवते नक्षत्राणि वा अपामायतनम् आयतनवान् भवते यो नक्षत्राणामायतनम् वेद आयतनवान् भवते आपो वै नक्षत्राणामायतनम् आयतनवान् भवते एवम् वेद योपामायतनम् वेद आयतनवान् भवते पर्जन्यो वा अपामायतनम् आयतनवान् भवते यः पर्जन्यस्यायतनम् वेद आयतनवान् भवते आपो वै पर्जन्यस्यायतनम्
ఆయతనవాన్ భవతే ఏవం వేద లోపామాయతనం వేద ఆయతనవాన్ భవతే సంవత్సరో వా అపామాయతనం ఆయతనవాన్ భవతే యః సంవత్సరస్యాయతనం వేద ఆయతనవాన్ భవతే ఆపో వై సంవత్సరస్యాయతనం ఆయతనవాన్ భవతే ఏవం వేద యో అత్వనాభం ప్రతిష్ఠితాం వేద ప్రత్యేవ తిష్ఠతే ఇంతద్విష్ణోర్బలమాహుః కాదిప్తిక్యం పరాయణం ఏకో యద్ధారయద్దేవః రేజతే రోదసే ఉభే పాతాద్విష్ణోర్బలమాహుః అక్షరాబ్దిత్యుచ్యతే త్రిపదాద్ధారయద్దేవః యద్విష్ణోరేకముత్తమం ఆతనుష్ ప్రతనుష్వ ఉద్ధమాధమ సంధమ ఆదిత్యే చంద్రవర్ణానాం గర్భమాదే పుమానో ఇతస్యగం సూర్యగతం చంద్రమసేర్సంకృధే వారాదం జనయాగ్రేగ్నిం ఏకోర్ద్రముచరే రాజాధిరాజాయ ప్రసంహ సాహిరే నమో భయం వై శ్రవణాయ కుర్మహే సమే కామాం కామకామాయ మహ్యం కామేశ్వరో వై శ్రవణో దదాతో కుబేరాయ వై శ్రవణాయ మహారాజాయ నమః ఓం తద్బ్రహ్మ ఓం తద్వాయుః ఓం తదాత్మ ఓం తత్సత్యం ఓం తత్సర్వం ఓం తత్పురోర్నమః అన్నశరది భూతేషు గుహాయాం విశ్వమూర్తిషు త్వం యజ్ఞస్త్వం వషట్కారస్త్వమింద్రస్త్వం రుద్రస్త్వం విష్ణుస్త్వం బ్రహ్మ త్వం ప్రజాపతిః త్వం తదాపః పోజోధీరసోమృతం బ్రహ్మ భూర్భువత్సవరోం ఈశాన సర్వ విద్యానాం ఈశ్వర సర్వభూతానాం బ్రహ్మాధిపతిర్ బ్రహ్మణోధిపతిర్ బ్రహ్మ శివో మే అస్తు సదా శివం సత్యం పరం బ్రహ్మ పురుషం కృష్ణ పింగళం ఊర్ధ్వరేతం విరూపాక్షం విశ్వరూపాయ వై నమో నమః నారాయణాయ విద్మహే వాసుదేవాయ ధీమహే తన్నా విష్ణు ప్రచోదయాత్ తత్పురుషాయ విద్మహే మహాదేవాయ ధీమహే తన్నా రుద్ర ప్రచోదయాత్ హరి ఓం.